श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीवेङ्कटाचलाधीशं श्रियाध्यासितवक्षसं सितचेतनमन्दारं श्रीनिवासमहं भजे। अद्यमया पूर्वोक्त एवं गुणविशेषणविशिष्टायामस्यां शुभदोष्य देवदेवस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूसमेत श्री सप्तगिरिश्रीनिवासस्वामिनः भक्ताञ्जनेयस्वामिनः सुदर्शनयोगनाथसिंहदेवता परिपूर्ण अनुग्रहप्रसादफलसिद्धं देशोऽयं सुभिक्षं भवतु। सर्वे प्रजानाम् आयुरारोग्य ऐश्वर्याभिमुच्छद्धं सैन्य त्रिदल दिग्विजयी प्रसादफलसिद्धं सर्वे प्रजानां सर्वे सैन्यानां संपूर्ण आयु आरोग्य प्राप्त्यर्थं सर्वत्र युद्धरंगे विजयी प्रसादफलसिद्धं सप्तगिरिश्रीनिवासस्वामिनः परिपूर्ण अनुग्रह प्रसादेन अस्यां शुभलिथोऽस्य देवदेवस्य भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूसमेतस्य श्री सप्तगिरिश्रीनिवासस्वामिनः परिपूर्णानुग्रहणाक्षफलसिद्धिद्वारा अस्मिन् देशे स्थितानां सर्वेषां सैनिकानां सैनिका कार्यवर्तॄणां सर्वेषां देशसेवकानां च आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं युद्धरङ्गेषु सकल नैपुण्य अस्त्रशस्त्र प्रयोग काले सकल दिग्विजय प्राप्त्यर्थं विशेषेण सर्वासां स्त्रीणां सकल सौभाग्य सिद्ध्यर्थं विशेषेण कृतत्रेताद्वापरयुगे स्थिता श्री महाविष्णुनिवा सकल धर्म संस्थापनार्थम् अस्मिन् लोके हैन्दव धर्म रक्षणार्थं गोब्राह्मण हितार्थं च सप्तगिरिश्रीनिवासस्वामिनः दिव्य आशीर्वचनं करिष्ये। ओम नमो नमो भगवते जायमानो परिपूर्णानुग्रहणाक्षमनसिद्धिर्भोजादिति भवन्तो महान्तो
गृह्णन्तु तथास्तु। कायिनः अनुग्रहेण सर्वेषां सैनिकानां च आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु तथास्तु। सर्वेषां स्त्रीणां च सकल सौभाग्य सिद्धिरस्तु तथास्तु। सर्व्याः